ओम श्री ह्रीं क्लीं ग्लौ गंग गणपत नम वरवरदर्वजनमे वजमा स्वाह ओम ऐं ह्रीं श्रीं श्री आत्रेन्म शिवशक्त रूपिणी न ओं नम शिवाय ओम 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 श्री गुरुभ्यो दत्तात्रेय स्वामी नम ॐ शां ं जामयीं ॐ रां दोमद्रं नमों नमः शिवाय वैं दत्तात्रे नमो ॐ भ्रूं श्रीं वीणदत्तलक्ष्मीदेव्ये न ॐ ह्रीं रां ह्रीं रां विष्णुशक्तेनो कमलाल श्रीमेरुचक्रमा नमः ॐ श्रीमात्रेण नम शिवाय ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ नमो विष्णवे नमः ओम नमो भगवते वासुदेवाय ध्रुव स्तुति ध्रुव योन प्रवेश मम प्रसुप्ता संये यतिधरस्वधा अन्यांशहस्तचरणश्रवणत्वगादी हस्तचरणश्रवणत्वगादि प्राणाङ्गमो भगवते पुरुषाय तुभ्यम् योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयच्चकिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् एकस्त्वमेव भगवन्निदमात्मशक्या मायाच्ययोरुगुणया महदाव्यशेषं पुष्पानुविश्व पुरुषस्तदसद्गुणेषु नानेव दारुषु विभाव सुवद्विभासि तद्दत्तया

पततां विमानात् भक्तिं मोहप्रवहतां त्वयि मे प्रसङ्गो भूयाधरन्तमहतामलाशयानां येनां चोल्पणमरु भवाब्धिं देशे भवद्गुणकथामृतपानमत्तः तेन स्मरन्त्यतितरां प्रियमेशमत्यं ये चुत सुहृ गृहवित्तधाराः ये त्वब्जना भवदीयवदारविन्द सौगन्ध लुब्दहृदयेषु कृतप्रसङ्गाः तिर्यज्ञगद् तिर्यज्ञगद्विजनसरी नृपदेव सदसद्विशेषम्

विद्यादयो विद्याशिक्तया अनुपूर्यत् अद्रम्मा विश्व भवमेकमनंतम् ज्ञानंतम् क्रमविकारमाघम प्रवज्ये सच्याशिशो हिबगवम् सवापादपद्मा मासी सदानुभजतः पुरुषादमुटे अप्येवमाय भगवान् बलिपातिधिनः वास्त्रिवत्सकः तरोस्मा श्रीमद्भागवत महापुराणे चतुर्दस्क नवमोध्या ध्रुवकृतुतिपूर्ण श्री नारायणाय नमः ओम नमो भगवते वासुदेवाय ओम नमो नारायणाय नमो वासुदेवाय ओम नमो भगवते वासुदेवाय नमो भगवते वासुदेवाद्रवस्ती संपूर्ण लोका लोका समस्ता सुच भवन्तु लोका समस्ता सुच भवन्तु ओम शांति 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 स्वस्ति